ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम् अस्तु अद्य वयं शत्रुप्रत्ययस्य पुनस्मरणं कुर्मः। शत्रुप्रत्यय इत्युक्ते किं? धातु समये कार्यद्वयं प्रचलति चेत् शत्रुप्रत्ययस्य उपयोगं कुर्मः। सम्यक्। यत्र कार्यद्वयं समानसमये भवति किल तदा शत्रुप्रत्यय वा शानच् प्रत्यय उपयुज्यामः। शत्रुप्रत्यय परस्मैपदी धातोः सह एव उपयुज्यं भवति, किन्तु शानच् आत्मनेपदी धातूनां सह एव एव भवति। अस्तु, अत्र शत्रुप्रातिपदिकं कथं वयं प्राप्नुमः? धातुः अधिकम् अत् किल, धातुः अधिकम् अत्, तत् पठ् अधिकम् अत् पठत् इति, पठत् इति शत्रुप्रत्ययान्त धातुः भवति, प्रातिपदिकं भवति। लिख् अधिकम् अत् लिखत् इति प्रातिपदिकं भवति। समानं शत्रुप्रत्ययः त्रिषु लिङ्गेषु एव भवति, पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे। पठ् इति प्रातिपदिकम् अस्ति, किन्तु पुल्लिङ्गे कथं भवति? पठन्, स्त्रीलिङ्गे पठन्ति, नपुंसकलिङ्गे पठत् इति। अस्तु, शत्रुप्रत्यय पुल्लिङ्गरूपं कथं वयं प्राप्नुमः? लट्लकार प्रथमपुरुष बहुवचनरूपं पठ् अस्ति चेत् तस्य लट्लकार प्रथमपुरुष बहुवचनरूपं किं भवति? पठन्ति इति। आम्, पठन्ति। तत्र पठन् अधिकं ति इति अस्ति, ति त्यजामः, पठन् एव तत्र शिष्यति, अतः पठन् इति शत्रन्तरूपं भवति। अस्तु, तादृशमेव लिख्, चि सर्वत्र लिख्, लिखन्ति, लिखन् अधिकं ति, लिखन् इति शत्रन्तरूपं भवति। चि, चिन्वन्ति इति भवति, चिन्वन् इति शत्रन्तरूपं भवति। अस्य रूपमपि पठन्, पठन्तौ, पठन्तः, लिखन्, लिखन्तौ, लिखन्तः, तादृशमेव। अस्तु, अनन्तरं स्त्रीलिङ्ग रूपं कथं भवति? स्त्रीलिङ्गरूपं वयं कथं प्राप्नुमः? लट्लकार प्रथमपुरुष एकवचनं। पुल्लिङ्गे किं भवति? पुल्लिङ्गे लट्लकार प्रथमपुरुष बहुवचनरूपं वयं पश्यामः, अत्र एकवचनरूपमेव पश्यामः। अत्र पठ् इति अस्ति, पठति, पठ् इति धातु, तस्य अनन्तरम् अ अधिकं ति अस्ति। अस्तु, अत्र ति इति गुणिताक्षरं, ति इति गुणिताक्षरात् पूर्वं किं भवति? अकारः भवति। अकारः भवति चेत् शत्रन्तरूपे नकारः आगच्छति। अस्तु, एकवारं लिख् अस्ति, लिखति इति लट्लकार प्रथमपुरुष एकवचनरूपं भवति। लिख् इति धातु, अकारः अधिकं ति।
ति इति गुणिताक्षरात् पूर्वं किं भवति? अकारः अस्ति. अकारः अस्ति चेत् शत्रन्तरूपे स्त्रीलिङ्गरूपे किं भवति? नकारः आगच्छति. लिखन्ति इति भवति. अत्र पश्यतु, दा इति धातु ददाति इति लट्लकार प्रथमपुरुष एकवचनरूपम् अस्ति. दद् अधिकम् आ अधिकं ति इति भवति. अत्र ति इति अक्षरात् पूर्वं किं भवति? अकारः भवति वा? न, आकारः अस्ति अत्र. यत्र अकारः न भवति तत्र शत्रन्तरूपे स्त्रीलिङ्गरूपे नकारः न आगच्छति. ददन्ति इति न भवति, ददति इति अस्ति. शृण्वति, शृणोति, ओ अस्ति, अकारः न अस्ति, अतः शृण्वति इति भवति. अस्तु, एतत् वयं दृष्टवन्तः. पुल्लिङ्गरूपं कोऽपि पठतु. पुल्लिङ्गरूपं पठतु. विजया भगिनी एव पठतु. नमस्कारः. शत्रुप्रत्ययः पुल्लिङ्ग पठन् शब्द पुल्लिङ्गरूपं. पठन् पठन्तौ पठन्तः, पठन्तं पठन्तौ पठतः, पठता पठद्भ्यां पठद्भिः, पठते पठद्भ्यां पठद्भ्यः, पठतः पठद्भ्यां पठद्भ्यः, पठतः पठतोः पठतां, पठति पठतोः पठत्सु, हे पठन् हे पठन्तौ हे पठन्तः. शब्दं किं तत्र? प्रातिपदिकं किं? प्रातिपदिकं पठन्. पठत् इति. पठत् पठत् पठत्. अस्तु. अतः तकारान्तः पठत् शब्दः. अस्तु. नपुंसकलिङ्गे कथं भवति? पठत् पठति पठन्ति. पठतु. पठत् पठत् पठन्ति. तृतीया विभक्ति सप्तमी विभक्ति पर्यन्तं समानमेव. पुल्लिङ्गमो नपुंसकलिङ्गं समानम् अस्ति. सम्यक्. अस्तु. अत्र वयं जानीमः शत्रन्त प्रत्ययान्तशब्दाः कथं भवति? विशेषणाः भवन्ति किल? अतः विशेषस्य लिङ्गं विभक्तिं वचनं च अनुसरति. अस्तु. स्त्रीलिङ्ग कोदे भगिनी स्त्रीलिङ्गरूपं पठतु. नमस्कारः. शत्रुप्रत्ययः स्त्रीलिङ्गं. पठत् पठत् शब्दः स्त्रीलिङ्गं. पठन्ति पठन्त्यौ पठन्त्यः, पठन्तीं पठन्त्यौ पठन्तीः, पठन्त्या पठन्तीभ्यां पठन्तीभिः, पठन्त्यै पठन्तीभ्यां पठन्तीभ्यः, पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः, पठन्त्याः पठन्त्योः पठन्तीनां, पठन्त्यां पठन्त्योः पठन्तीषु, हे पठन्ति हे पठन्त्यौ हे पठन्त्यः. अस्तु. एकम् अभ्यासं कुर्मः. शत्रुप्रत्ययान्त. अर्चकाः तीर्थं डैश् उपविष्टवन्तः सन्ति. ददाति इति दत्तमस्ति. अत्र किं भवति? अर्चकाः तीर्थं ददतः उपविष्टन्तः सन्ति. बहु सम्यक्. ददतः इति लिङ्गं वचनं विभक्ति च वदतु. अर्चकाः प्रथमा विभक्ति बहुवचनं, अतः ददतः बहुवचने आगच्छति. बहुवचनं. पुल्लिङ्गरूपं प्रथमा विभक्ति बहु. सम्यक्. अनन्तरं भगवद्गीतां डैश् भक्तेन आनन्दः अनुभूतः शृणोति इति दत्तमस्ति. अत्र भगवद्गीतां शृण्वन्तां
भक्तेन आनन्दः अनुभूतः शृण्वन्तां वा भगवद्गीतां द्वितीया विभक्ति मध्ये आगच्छति किल महोदय आम् आम् सम्यक् शृण्वन्तीं तद् स्त्रीलिङ्गे आगच्छति विजया भगिनी भवती किं वदति शृण्वन्तः वा भगिनि शृणु अत्र शृणोति इति भवति किल तस्य शत्रान्तरं शृण्वन् शृण्वति कस्य विशेषणं भवति विशेष्यं किम् अत्र भगवद्गीतां वा भक्तेन वा भक्तेन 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 अतः किं भवति अत्र शृण्वता शृण्वता भगवद्गीतां शृण्वता भक्तेन आनन्दः अनुभूतः अस्तु वा भगिनि अहं न अवगच्छामि भगिनि किं न अवगच्छति शृण्वता सर्वदा प्रथमे यद् दीयमस्ति तथैव विशेषणं भवति इति न भगिनि कस्य विशेषणं भवति इति वयं पश्यामः भगवद्गीतां हू इस् हियरिङ्ग् भक्तः हियरिङ्ग् रैट् भगवद्गीतां हियरिङ्ग् वा न भक्तः एव हियरिङ्ग् अतः का शृणोति भक्तः एव शृणोति किं शृणोति सः भगवद्गीतां शृणोति भगिनि भक्तः पुल्लिङ्गे एव आगच्छति किल शृण्वता किमर्थं शृण्वन् तृतीया विभक्ति एकवचनं तृतीया विभक्ति ओ ओके अस्तु अस्तु शृण्वन् इति भवति किल शृण्वन् इति तस्य रूपं वदतु शृण्वन् शृण्वन्तौ शृण्वन्तः अनन्तरं वदतु सप्तविभक्तेः रूपं वदतु भगिनि शृण्वन्तं शृण्वन्तौ शृण्वतः अनन्तरं न जानामि भगिनि अहं स्मृतवती क्षम्यताम् शृण्वन् शृण्वन्तौ शृण्वन्तः शृण्वन्तौ शृण्वन्तः अतः शृण्वन्तं शृण्वन्तौ शृण्वतः अनन्तरं शृण्वन्ता शृण्वता वा शृण्वन्ता वा शृण्वन्ता नकारः न अस्ति किल शृण्वता शृण्वता शृण्वद्भ्यां शृण्वद्भिः शृण्वते शृण्वद्भ्यां शृण्वद्भ्यः शृण्वतः शृण्वद्भ्यां शृण्वद्भ्यः शृण्वतः शृण्वतोः शृण्वतां शृण्वति शृण्वतोः शृण्वत्सु हे हे शृण्वन्तौ हे शृण्वन्तः तथैव एक मिनिट भगिनि in that previous slide and first prathama vibhakti ekavachanam dvivachanam bahuvachanam and then in the dvitiya vibhakti ekavachanam bahuvachanam all these 5 places are named as sarvanama sthanam in these 5 places only the nakarah agachati in the other places nakarah na agachati वदति भगिनि पुनः एकवारं वदतु भगिनि प्रथमा विभक्ति all the 3 vachanas and then the dvitiya vibhakti ekavachanam and dvivachanam in all these 5 places are coined as sarvanama sthanam okay so in these 5 places only the nakarah agachati in the other places no nakarah अस्तु अस्तु
संबोधना मध्ये Sambodhana is as usual from the Prathama Vibhakti only it's coming now. Only you are adding it as K. Oh, That's all. So it ஆமா. follows the Prathama Vibhakti, Oh, Sambodhana. So the other these usually we Vibhakti means all the 7 Vibhaktis from Prathama to Saptami only, right? अस्तु धन्यवादः भगिनी. सम्यक्. अतः ओके. नूतनगृहं डैश् क्षालयति कर्मकर्यः धनं प्राप्तवत्यः. स्त्रीलिङ्गं भगिनि. एकनिमिषम्. प्राप्तवत्यः. नूतनगृहं क्षालयति कर्मकर्यः. अस्तु. अत्र किं भवति? गोदे भगिनी किं वदति? क्षालयत्यः वा भगिनी? तादृशं भवति वा? प्रथमा विभक्ति स्त्रीलिङ्गं बहुवचनं. तादृशं भवति वा भगिनी? कर्मकरी भगिनि. कर्मकरी कर्मकर्यः. कर्मकर्यः बहुवचने अस्ति. शालयन्त्यः इति भवति किल? अत्र प्राप्तवत्यः कर्मकर्यः धनं प्राप्तवत्यः. The entire sentence belongs to Srilingam भगिनि. So क्षालयन्त्यः टङ्कनदोषमस्ति. अस्तु. शालयन्ती शालयन्त्यौ शालयन्त्यः किल? शालयन्तः इत्युक्ते पुल्लिङ्गे पुल्लिङ्गे अस्ति. अस्तु अस्तु भगिनि. अनन्तरं डैश् पतति शिलानां वेगः महान्. पतच्छु शिलानां षष्ठी विभक्ति बहुवचनं. शिलानाम இல்ல பதந்தியாம் शिलानाम வருமா? அதுதான் பதந்தீனாம் पतन्तीनां शिलानाम. शिलानाम is a स्त्रीलिंगम, right? शिला is स्त्रीलिंग. अतः पतन्तीनां शिलानां वेगः महान्. पतन्तीनां शिलानां वेगः महान्. अस्तु. अनन्तरं षष्ठी विभक्ति अस्तु. पक्षपातं डैश् करोति तस्मै एषा कुप्यति. करोति इति अस्ति. कुर्वते. अत्र लिङ्गं विभक्ति चतुर्थी विभक्ति पुल्लिङ्गं तस्मै. पुल्लिङ्गम् एकवचनं किल? पुल्लिङ्गम् एकवचनं. अस्तु. कुर्वते पक्षपातं कुर्वते तस्मै एषा कुप्यति. अस्तु. अनन्तरं डैश् निन्दति दुर्जनान् जनाः दूरीकुर्वन्ति. निन्दतः दुर्जनान् जनाः दूरीकुर्वन्ति.
अत्र विभक्ति जनाः द्वितीया क्षम्यतां प्रथम बहुवचने आगच्छति दुर्जनान् जनाः दुर्जनान् द्वितीया विभक्ति बहुवचनं द्वितीया विभक्ति बहुवचनं निन्दतः निन्दतः सम्यक् निन्दतः दुर्जनान् जनाः दूरीकुर्वन्ति अत्र निन्दतः इति कस्य विशेषणं भवति जनाः दुर्जनान् दुर्जनान् जनाः दुर्जनान् जनाः निन्दतः दुर्जनान् दूरीकुर्वन्ति इति भवति निन्दतः दुर्जनान् दुर्जनान् इति द्वितीया विभक्ति बहुवचनरूपमस्ति तस्य एव विशेषणं भवति निन्दतः अस्तु वा अनन्तरं जलबन्धात् जलं डैश् निर्गच्छति अस्ति निर्गच्छत् अस्ति निर्गच्छत् अस्ति नपुंसकलिङ्गं नपुंसकलिङ्गं सम्यक् विभक्ति किं प्रथमा विभक्ति प्रथमा विभक्ति एकवचनं कस्य विशेषणमस्ति जलं जलस्य विशेषणमस्ति अस्तु वा सम्यक् सुरां डैश् पिबति जनैः नियुद्धं कृतम् अत्र पिबति इति अस्ति पिबद्भिः सुरां पिबद्भिः जनैः नियुद्धं कृतं सम्यक् अत्र तृतीया विभक्ति बहुवचनं पुल्लिङ्गं वा नपुंसकलिङ्गं वा किं भवति पुल्लिङ्गम् अस्ति कस्य विशेषणं भवति जनैः सम्यक् बहु सम्यक् सो सुरां पिबद्भिः जनैः नियुद्धं कृतम् प्रशस्तिं डैश् प्राप्नोति इति भवति अत्र टङ्कनदोषमस्ति प्राप्नोति बालाय ते धनं दत्तवान् इति अस्ति प्रशस्तिं प्राप्नुते सम्यक् चिन्तयन्तु चतुर्थ्यां प्राप्नुते इति अस्ति बालाय ते धनं दत्तवान् बालाः पुल्लिङ्गं चतुर्थी एकवचनं चतुर्थी विभक्ति एकवचनम् अस्तु प्रथम बालाय शत्रुप्रत्ययान्त रूपम् ओके तस्य प्रातिपदिकं कथं वयं प्राप्नुमः प्राप्नुवन् इति भवति किल प्राप्नुवन् इति पुल्लिङ्गरूपं भवति तथा कथं भवति चतुर्थी विभक्ति मध्ये प्राप्नुवन् प्राप्नुवन्तौ प्राप्नुवन्तः प्राप्नुवन्तौ प्राप्नुतः प्राप्नुता प्राप्नुभ्यां प्राप्नुभिः प्राप्नुते एकनिमिषं प्राप्नुवते सम्यक् प्राप्नुवता प्राप्नुवते प्रशस्तिं प्राप्नुते बालाय ते धनं दत्तवान् अस्तु दत्तवन्तः इति भवनीयम् अत्रापि एक टङ्कनदोषमस्ति अस्तु अनन्तरम् असत्यं डैश् कथयति तस्यां मम विश्वासः नास्ति अत्र किं भवति कथयन्त्यां तस्यां तादृशं भवति वा सप्तमी विभक्ति स्त्रीलिङ्गम् एकवचनं कथयन्त्यां सम्यक् असत्यं कथयन्त्यां तस्यां मम विश्वासः नास्ति
अस्तु वा? सम्यक्। अनन्तरं वयं सन्धिं एकनिमिषं पश्यामः। भगिनि, पञ्चमवाक्यं पुनः एकवारं कृपया वदतु भगिनि। प्रीवियस् स्लैड्। पक्षपातं कुर्वते वा? आं भगिनि। किं भवति अत्र? तस्य अर्थं किं भगिनि? वाक्यस्य अर्थं। पक्षपातम् इत्युक्ते अनफेयर you are taking sides, right? No, favoring for one You side. are favoring somebody, you are taking sides. Partiality. So Partiality. she is angry, kupyati, she is angry on whoever takes sides. Partiality, showing partiality. Whoever takes sides, she is angry on them. Whoever shows partiality, she is angry on them. That's it. Tasmai on those, yes, on those people. Tasmai, on those people who take sides, who do partiality. That's what. Tasmai. Kurvate tasmai. People who are taking. अस्ति किल भगिनि? Esha, that girl, whoever is the girl, okay? That girl, she is angry. On whom? On people who are taking sides. Okay. तत्र चतुर्थी पुल्लिङ्गमेव, चतुर्थी विभक्ति तस्मै इति आगच्छति खलु, तस्मै इति पुल्लिङ्गरूपमेव अस्ति। अस्तु अस्तु भगिनि, धन्यवादः। अस्तु, सन्धि, जष्ट्वसन्धि। जष्ट्वसन्धि इत्युक्ते यत्र वर्गीयव्यञ्जनं पूर्वपदे वर्गीयव्यञ्जनमस्ति, पञ्चमवर्णः विहाय अनन्तरं मृदुव्यञ्जनं वा स्वरः भवति, तत् वर्गीयव्यञ्जनस्य स्थाने किं भवति? तृतीयवर्णः आदेशः भवति, तद् भवति जष्ट्वसन्धि। मृदुव्यञ्जनानि के के वदन्तु। मृदुव्यञ्जनानि तत्तद्वर्णाः वर्णस्य तृतीय अथवा चतुर्थवर्णाः। अनन्तरं य र ल व ह। सम्यक्। प्रथम द्वितीय एते त्यक्त्वा सर्वम्। अस्तु, अस्तु। अनन्तरं स्वरः। तत्र पञ्चमवर्णः अपि आगच्छति वा? अनुनासिकम् इति अनुनासिकः इति वदामि चेत् तत्र किं भवति? पञ्चमवर्णः एव आगच्छति। अस्तु, अतः एव अत्र वयं कथं वर्गीयव्यञ्जनं पञ्चमवर्णः विहाय इति वयं तादृशमेव वयं वक्तव्यम्। अस्तु, श्चुत्वसन्धि किं? श्चुत्वसन्धि इत्युक्ते सकारः तस्य अनन्तरं षकारः, सकारः वा तवर्गः, तस्य अनन्तरं षकारः वा च वर्गः भवति चेत् सकारस्य स्थाने षकारः, तवर्गस्य स्थाने च वर्गः आदेशो भवति किल? अस्तु, ष्टुत्वसन्धिमध्ये सकारः पूर्वपदे सकारः वा तवर्गः, तस्य अनन्तरं षकारः वा टवर्गः भवति चेत् सकारस्य स्थाने षकारः, तवर्गस्य स्थाने टवर्गस्य आदेशो भवति। अस्तु, उदाहरणानि कोऽपि वक्तुं शक्यते वा? एकम् उदाहरणं, श्चुत्व ष्टुत्व। श्चुत्वसन्धि एकम् उदाहरणं वदतु।
अहं वदामि वा भगिनि? वदतु भगिनि। तत् ज्ञात्वा ज्ञात्वा न श्रूयते। विजया भगिनी वदति वा? वदतु। हरिष्येते। हरिस् अधिकं शेते, अधिकं शेते। हरिष्येते। सकारः अनन्तरं शकारः, सकारस्य स्थाने शकारः आगच्छति। सम्यक्। अनन्तरं ष्टुत्वसन्धि एकम् उदाहरणं वदतु। तत्टीका। तट्टीका। सम्यक्। तत्र किं भवति? तकारस्य स्थाने तकारः आदेशः भवति। तट्टीका। सम्यक्, बहु सम्यक्। अनन्तरम् अत्र अनुस्वारसन्धिः। अनुस्वारसन्धिः इत्युक्ते किम्? मकारः पदान्ते मकारः। अत्र किं भवति? व्यञ्जनम् आगच्छति चेत् दट् इस् मकारस्य अनन्तरं व्यञ्जनं भवति चेत् तत्र अनुस्वारः आगच्छति। तथैव पदान्ते भवति चेदपि मकारः आगच्छति। अस्तु। अनन्तरं चर्त्वसन्धि। चर्त्वसन्धि इत्युक्ते किम्? पूर्वपदस्य वर्गीयव्यञ्जनानि पञ्चमवर्णः विहाय परपदस्य कर्कषव्यञ्जनानि आगच्छति चेत् प्रथमवर्णः तत्तद्वर्गस्य प्रथमवर्णाः आदेशः भवति। बहु सम्यक्। अस्तु। अत्र वर्गीयव्यञ्जनं भवति, तस्य अनन्तरं पञ्चमवर्णः विहाय एव वर्गीयव्यञ्जनानि भवति, तस्य अनन्तरं कर्कषव्यञ्जनं भवति चेत् वर्गीयव्यञ्जनस्य स्थाने क च ट त प्रथमव्यञ्जनस्य आदेशो भवति। अस्तु। अनुनासिकसन्धिः। तत्र किं भवति? पूर्वपदे वर्गीयव्यञ्जनमस्ति, अनन्तरम् अनुनासिकः भवति चेत् तस्य वर्गीयव्यञ्जनस्य स्थाने तत्तद्वर्गीय पञ्चमवर्णः आदेशो भवति। क वर्गः अस्ति, अनन्तरम् अनुनासिकः अस्ति चेत् क वर्गस्य वर्णस्य स्थाने ङ इति आदेशो भवति। समानं च वर्गः भवति चेत् ञ, ट वर्गः अस्ति चेत् नकारः, त वर्गः भवति चेत् नकारः, प वर्गः अस्ति चेत् मकारः। अस्तु। अस्तु। अत्र परसवर्णसन्धिः। अत्र पूर्ववर्णः किं भवनीयम्? अनुस्वारः। अनुस्वारसन्धिः कृत्वा एतद् भवति। अनुस्वारः अस्ति, तस्य अनन्तरं क वर्गः वा च वर्गः कोऽपि एक वर्गीयव्यञ्जनं भवति चेत् तस्य अनुस्वारस्य स्थाने पञ्चमवर्णस्य आदेशः भवति। य व ल भवति चेत् अनुनासिकसहित यकारः वकारः लकारः अस्ति। त वर्गः पूर्ववर्णे तकारः थकारः दकारः धकारः अस्ति चेत् तस्य अनन्तरं लकारः भवति चेत् त थ द ध तस्य स्थाने लकारस्य आदेशो भवति। नकारः अस्ति चेत् अनुनासिकसहित लकारस्य आदेशो भवति। अस्तु। Actually, Anunasika and Parasarna are reverse. रिवर्स् इति तु न वक्तुं शक्नुमः भगिनि। Actually, न वक्तुं शक्नुमः। पूर्ववर्णः वर्गीयव्यञ्जनानि in the previous slide. अस्तु।
अत्र पश्यतु पूर्ववर्णः वर्गीयव्यञ्जनं परवर्णः अनुनासिक अनुनासिक अस्ति आदेशः अगेन् पञ्चमवर्णाः पञ्चमवर्णः किन्तु परसवर्णे किं भवति परसवर्णे अनुस्वारः अस्ति दट् इस् द लेफ्ट् सैड् इन्स्टेड् अनुस्वारः अस्ति तस्य अनन्तरं वर्गीयव्यञ्जनं दट् इस् दिस् टु आर् रिप्लेस्ड् पूर्ववर्णः परवर्णः इट् इस् इण्टर्चेञ्जिङ्ग् एक्चुअली न न न न न अनुनासिक नास्ति भगिनी पूर्ववर्णे अनुनासिक नास्ति अनुस्वारः अस्ति अस्तु वा अनुस्वारः अस्ति only these things are actually अत्र पश्यतु अनुस्वारः अस्ति अनुस्वारः अनन्तरं वर्गीयव्यञ्जनं आदेशः अगेन् द सेम् आदेशः तथैव पञ्चमवर्णः एव आदेशः भवति अत्रापि वयं जानीमः पदान्ते अनुस्वारः भवति चेत् विकल्पेन एव भवति किल पदान्ते भवति चेत् विकल्पेन भवति यथा अहं करोमि तत्र अहं करोमि अपि वक्तुं शक्यते नो चेत् अहं करोमि इत्यपि वक्तुं शक्यते तादृशं विकल्पेन भवति नित्यं कुत्र उपसर्गः अपि भवति चेत् उपसर्गे अनुस्वारः भवति चेदपि विकल्पेन एव भवति पदमध्ये भवति अनुस्वारः भवति चेत् नित्यं भवति कम्पते तादृशम् अस्तु अनन्तरं वयं पश्यामः दृष्टवन्तः अत्र गमुडागमसन्धिमध्ये किं भवति पूर्ववर्णे पूर्ववर्णः ञ न न इति भवनीयं तस्मात् पूर्वं ह्रस्वस्वरः अस्तु ह्रस्वस्वरः अनन्तरं ङ न न इति भवनीयं पूर्व पदे परपदे स्वरः अस्ति चेत् तर्हि तस्य तत् किं भवति ङ न न इति आगमः भवति आगमः आदेशः इत्युक्ते किम् it is changing the परिवर्तनं आगम means extra one thing आदेशः इत्युक्ते एकवर्णस्य स्थाने अन्यवर्णः आगच्छति आगमः इत्युक्ते वर्णस्य परे वा तस्य पूर्वं वा एक नूतनवर्णः तत्र आगच्छति नूतनस्य वर्णस्य एक योजनं भवति तद् भवति आगमः आगमः मित्रवत् भवति आदेशः शत्रुवत् भवति तादृशं वयं वक्तव्यम् अनन्तरं वयं पश्यामः पूर्वसवर्णसन्धि अद्य पूर्वसवर्णसन्धि पश्यामः अत्र पूर्वपदे किं भवति वर्गस्य तृतीयवर्णः भवति ग ज ड द ब इति जष्ट्वसन्धि कृत्वा किम् आगच्छति ग ज ड द ब आगच्छति किल समान तृतीयवर्गः भवनीयम् अनन्तरं हकारः परवर्णे हकारः अस्ति चेत् किं भवति हकारस्य स्थाने अत्र हकारस्य स्थाने वर्गस्य चतुर्थः वर्णः आदेशो भवति till now what did we see the purva varna whatever was that all the adesha was there on that here it is on the paravarna okay so here what is happening the purva पदस्य अन्तिमवर्णः किं भवनीयं वर्गस्य तृतीयवर्णः ग ज ड द ब इति भवनीयं तस्य अनन्तरं परपदस्य आदि अक्षरं किं भवनीयं हकारः तदा किं भवति वर्गस्य चतुर्थः वर्णः हकारस्य स्थाने वर्गस्य चतुर्थः वर्णः आदेशो भवति अस्तु वा कस्य चतुर्थवर्णः यथा यत् वर्गम् अस्ति तत्र ग अस्ति चेत् क वर्गः अस्ति क वर्गस्य चतुर्थः वर्णः किं घ
अतः हकारस्य स्थाने घ इति आगच्छति। ओके, अत्र पश्यतु, तद् अधिकं हितम् इति अस्ति। दकारः अस्ति, तृतीयवर्णः दकारः अस्ति, तस्य अनन्तरं किं भवति? हकारः। दकारः किं वर्गस्य तृतीय अक्षरमस्ति? तवर्गस्य। तवर्गस्य चतुर्थ अक्षरं किं? ध। अतः हकारस्य स्थाने धकारः, तद्धितं, तादृशम्। अस्तु। वाग् अधिकं हीनः, वाग् घीनः, ग घ, वाग्घीनः, तादृशं भवति। अस्तु। पश्यामः, जगत् अधिकं हितम् इति अस्ति। विच्छेदं कृत्वा ज ग इत् तकारः अस्ति, अनन्तरं हकारः अस्ति, हकारः इतम् इति अस्ति। किं करणीयं? जष्ट्वं करणीयं। हकारः अस्ति किल, अतः जष्ट्वं करणीयं। जष्ट्वं कृत्वा ज ग इद् इति आगच्छति। तकारस्य स्थाने तृतीयवर्णः द, तस्य अनन्तरं ह आगच्छति। ह आगच्छति, अतः पूर्वसवर्णसन्धि किं भवति? जगद्धितं। हकारस्य स्थाने धकारः, अतः जगद्धितम् इति। अस्तु वा? सम्राट् हसति इति अस्ति। सम्राट् अधिकं हकारः अधिकम् अ अधिकं सति। अत्र प्रथमे किं करणीयं? जष्ट्वं। जष्ट्वं भवति चेत् सम्राड्। ट वर्गस्य तृतीयवर्णः डकारः, अतः सम्राड् हसति इति आगच्छति। पूर्वसवर्णः करणीयम्, अनन्तरं तृतीयवर्णः अस्ति, अनन्तरं हकारः अस्ति, अतः पूर्वसवर्णः करणीयं। सम्राड् हसति इति भवति। डकारः अनन्तरं ढकारः। अस्तु वा? अवगच्छन्ति किल भगिनी? परपदे सदैव हि ह तादृशम् आगच्छति वा? सदैव हकारः एव, सदैव हकारः एव। अस्तु वा? परन्तु नामं किमर्थं पूर्व इति अस्ति भगिनी? परपद एव आगच्छति किल? पूर्वसवर्ण, सवर्ण इत्युक्ते एक किं वदामः, पूर्वपदस्य like same sound, or t, like t is there, then sorry, d is there, then dh. सवर्णः इत्युक्ते किं? सेम् वर्णः। सेम् वर्णः नास्ति, सेम् sound of the same type. Like savarna dirgha sandhi is there, like same like that. savarna dirgha sandhi, what is that? A is there, you can join. So पूर्ववर्णस्य savarna hakarasya स्थाने आदेशः। सम्यक्, அதனால தான் அது பேரு पूर्वसवर्ण। पूर्वसवर्णसन्धि। पूर्व किं भवति? डकारः अस्ति, तस्य एव सवर्णः अत्र अस्ति, तादृशम्। अस्तु वा? परन्तु परपदस्य स्थाने एव अन्य वर्णः भवति किल? ஆமா, அதுதான் பூர்வ வர்ணத்தினுடைய இது என்னவோ அது வந்து ஹகாரஸ்ய பிளேஸ்ல வரும். கரெக்ட். அதனால அது பேர் பூர்வ சவர்ணம். அங்க அதுதான் ஆதேசம் நடக்குது. ओके, अस्तु। अत्र केचन उदाहरणानि पश्यामः। वणिग् अधिकं हसति। वणिग् हकारः अस्ति, ग इति तृतीय अक्षरमस्ति,
क वर्गस्य चतुर्थाक्षरं किं भवति? घ। अतः वणिघ्घसति इति, वणिघ्घसति। अनन्तरम् अब् अधिकं ह्रासः। अब् तृतीय, बकारः तृतीयवर्णः, हकारस्य स्थाने भकारः आगच्छति, अभ्रासः। ओके। पतद् हिमं, पतत् अस्ति, पतत् जष्ट्वं भवति, तस्य अनन्तरमेव पतद् इति आगच्छति। पतत् अस्ति, तकारस्य स्थाने दकारः आगच्छति जष्ट्वं कृत्वा, अनन्तरं पतद् अधिकं हिमं, पतद्धिमं, तादृशम् अस्तु वा? सुहृद् अधिकं हृष्टः, सुहृद्धृष्टः। हकारस्य स्थाने धकारः। धावत् हरिणः, तकारस्य स्थाने दकारः जष्ट्वं भवति, तस्य अनन्तरं हकारः अस्ति, अतः पूर्वसवर्णः, धावद्धरिणः। जगद् अधिकं हिताय, जगद् हिताय, जगद्धिताय, तादृशम् अस्तु वा? कोऽपि सन्देहाः सन्ति वा? अस्तु। पूर्वसवर्णसन्धि वैकल्पिकसन्धिः भवति। वैकल्पिकसन्धिः इत्युक्ते आप्षनल् अस्ति, न करोति चेदपि सम्यक् एव। वयं वणिग् हसति इत्यपि वयं वक्तुं शक्नुमः, अस्तु वा? पतत् हिमं, तादृशं वक्तुं शक्नुमः, किन्तु कर्तुमपि शक्यते, पूर्वसवर्णः कर्तुमपि शक्यते, आप्षनल् एव अस्ति, अस्तु वा? अनन्तरम् एकमपि सन्धि, हल् सन्धिः, व्यञ्जनसन्धेः मध्ये सन्धेः अन्तिमसन्धिः अस्ति छत्वसन्धिः। छत्वसन्धिः, छत्वसन्धिः अपि वैकल्पिकसन्धिः एव, आप्षनल् एव अस्ति, अस्तु वा? अत्र किं भवति? वर्गप्रथम, पूर्वपदस्य अन्तिमाक्षरं किं भवति? वर्गस्य प्रथमवर्णः भवनीयम्, अस्तु वा? अत्र पूर्वसवर्णमध्ये किं वयं दृष्टवन्तः? तृतीयवर्णः भवनीयं, किन्तु अत्र प्रथमवर्णः भवनीयं, क च ट त प एतादृशम्। अनन्तरं परपदे किं भवनीयं? शकारः। शकारः, तस्य अनन्तरं स्वरः वा हयवरल वा वर्गस्य पञ्चमवर्णः। अस्तु वा? किं भवनीयं? शकारः, शकारस्य अनन्तरं स्वरः वा हयवरल वा वर्गस्य पञ्चमवर्णः। एते सन्ति चेत् शकारस्य स्थाने छकारस्य आदेशः भवति, अस्तु वा? एकवारं पुनः वदामि। पूर्ववर्णस्य अन्तिम अक्षरं वर्गस्य प्रथमवर्णः भवनीयम्, इत्युक्ते क च ट त प। अनन्तरं परवर्णे किं भवनीयं? शकारः। शकारस्य अनन्तरं स्वरः वा हयवरल वा वर्गपञ्चमम् भवति चेत् शकारस्य स्थाने छकारस्य आदेशो भवति, अस्तु वा? अत्र सत् अधिकं शास्त्रम् इति अस्ति। तकारः अस्ति, वर्गस्य प्रथमवर्णः तकारः, तस्य अनन्तरं शकारः, शकारस्य अनन्तरं किम् अस्ति? आकारः अस्ति, आ इति स्वरः अस्ति, अतः
अत्र वयं छत्वसन्धि कर्तुं शक्नुमः. सत् अधिकं शास्त्रं सच्छास्त्रम् इति. शकारस्य स्थाने छकारः. अस्तु, सच्छास्त्रम् इति. वाक् अधिकं शरः. अस्तु वा? ककारः अस्ति, वर्गस्य प्रथमवर्णः ककारः. अनन्तरं शरः, श अधिकम् इष् अधिकम् अकारः, अ इति स्वरः भवति. अतः वाक्छरः इति शकारस्य स्थाने छकारः. वाक्छरः इति पदं भवति. तत् अधिकं शीलम्. अस्तु वा? तत् अधिकं शीलम्. विच्छेदं कृत्वा लिखामः. तत् अधिकं श अधिकं इ, शी इति अस्ति. श शकारः, तस्य अनन्तरं किं भवति? इ इति अस्ति. विच्छेदं अस्तु, शी इति अस्ति. अतः अत्र किं भवति? तकारः, तकारस्य अनन्तरं शकारः अस्ति. सन्धि किं तत्र? चुत्वसन्धि पहले श्चुत्वसन्धि. श्चुत्वसन्धि आदौ श्चुत्वसन्धि एव करणीयम्. अतः अनन्तरं तकारस्य स्थाने चकारः आगच्छति. अस्तु वा? तकारः आगच्छति. इदानीं किं करणीयं? चकारः, शकारस्य स्थाने छकारः, छत्वं भवति अत्र. अतः तच्छीलम् इति. अस्तु वा? प्रथमं श्चुत्वम् अस्ति. तकारः अस्ति, तकारस्य स्थाने चकारः. एतत्तु निश्चयेन करणीयमेव नित्यम्. अस्तु, तस्य अनन्तरं किं भवति? चकारः अस्ति, वर्गस्य प्रथमवर्णः. अनन्तरं शकारः अस्ति, तस्य अनन्तरं स्वरः इ इति अस्ति. अस्तु वा? अतः शकारस्य स्थाने छकारः. तच् छीलम् इति. एकमपि. मृद् अधिकं शकटिका इति अस्ति. मृद् अधिकं शकटिका. तस्य विच्छेदनं कुर्मः. मृ इद् अधिकम् इष् अधिकम् अकारः अधिकं कटिका इति अस्ति. अस्तु वा? दकारः तृतीयवर्णः अस्ति, अनन्तरं शकारः अस्ति. अतः प्रथमं किं करणीयं? चत्वं भवति. चत्वसन्धि भवति अत्र. मृ दकारस्य स्थाने तकारः, वर्गस्य प्रथम अक्षरं तकारः आगच्छति. शकारः अ सर्वं तादृशमेव भवति. अनन्तरं श्चुत्वं. तकारः अस्ति, शकारः अस्ति, अतः श्चुत्वं भवति. मृच् तकारस्य स्थाने चकारः. अस्तु वा? अनन्तरं छत्वसन्धि. शकारस्य स्थाने छकारः. शकारस्य अनन्तरं किं भवति? अकारः अस्ति, स्वरः एव अस्ति. अतः छत्व, अत्र छत्व इति कर्तुं शक्नुमः. अतः मृच्छकटिका. मृच्छकटिका. प्रवेशपाठस्य मृच्छकटिका इति अस्ति. ग्रन्थमा? काव्यम्. अस्तु. गोदे भगिनी, कोऽपि सन्देहः अस्ति वा? अवगन्तुम् अपि किञ्चित् क्लिष्टकरं भवति भगिनि. जानामि. एकवारम् अहं पुनः वदामि. अत्र चत्व दकारः तृतीयवर्णः अस्ति, तस्य अनन्तरं शकारः. शकारः किं भवति? कर्कशव्यञ्जनं भवति किल? कर्कशव्यञ्जने आगच्छति शकारः, स श श किल? अतः किं भवति? चर्त्वसन्धि भवति. चर्त्वसन्धिमध्ये कथं भवति? तृतीयवर्णः, तस्य अनन्तरं कर्कशं भवति चेत् तृतीयवर्णस्य स्थाने प्रथम अक्षरम् आगच्छति.
अतः दकारस्य स्थाने तकारः अस्तु चर्त्वं भवति। इदानीं किं भवति तकारः अस्ति शकारः अस्ति तवर्गः शकारः तवर्गः शवर्गः भवति चेत् किं भवनीयं श्चुत्वं किल सकारः वा तवर्गः तस्य अनन्तरं शकारः वा च वर्गः भवति चेत् किं भवति सकारस्य स्थाने शकारः तवर्गस्य स्थाने च वर्गस्य आदेशो भवति अतः तकारस्य स्थाने च वर्गः च अस्तु वा इदानीं चकारः अस्ति वर्गस्य प्रथमव्यञ्जनम् अनन्तरं शकारः अस्ति किन्तु छत्वं भवनीयं चेत् किं तत्र अस्ति शकारस्य अनन्तरं स्वरः भवनीयम् अतः अत्र अस्ति अतः छत्वं मृच्छकटिका शकारस्य स्थाने छकारः अस्तु एकम् फार्मुला डेरिवेशन् इव दृश्यते भगिनि अत्र पश्यतु तद् अधिकं शिवः अस्तु विच्छेदं कृत्वा किं भवति त इद् शकारः इ वः अस्तु इदानीं किं भवति कोदे भगिनी वक्तुं शक्यते वा दकारः अस्ति तृतीयवर्णः तस्य अनन्तरं शकारः कर्कशव्यञ्जनः अतः किं भवति प्रथमं चर्त्वसन्धि बहु सम्यक् चर्त्वसन्धि दकारस्य स्थाने तकारः अतः एतादृशं चर्त्वसन्धि भवति तस्य अनन्तरं तकारः अस्ति शकारः अस्ति किं भवनीयं श्चुत्वसन्धि तकारस्य स्थाने चकारः आगच्छति अस्तु इदानीं पश्यतु चकारः अस्ति प्रथमवर्णः अनन्तरं शकारस्य अनन्तरं किं भवति तस्य एकः स्वरः अस्ति तत्र किल अतः छत्वं भवति चेत् कथं भवति शकारस्थाने चकार अतः what is the final word तच्छिवः अस्तु केचन उदाहरणानि पश्यामः तत् अधिकं श्रुत्वा इति शकारः अस्ति किल श्रुत्वा जस्त्वं चुत्वं चत्वं सम्यक् अतः तत् श्रुत्वा श्चुत्वम् अस्ति तकारस्य स्थाने चकारः शकारस्य स्थाने छकारः अस्ति तत् श्रुत्वा तत् अधिकं शीलं तादृशमेव तत् तकारस्य स्थाने चकारः श्चुत्वम् अनन्तरं छत्वं नास्ति अत्र श्चुत्वस्य अनन्तरं तस्य अनन्तरं छत्वं बृहत् अधिकं शकटं बृहत् तकारः अस्ति तकारस्य अनन्तरं शकारः शकारस्य अनन्तरम् अकारः अतः जष्ट्वं न अस्ति अत्र जष्ट्वं न भवति तकारः तकारस्य वर्णः भवति चेत् श्चुत्वमेव तकारस्य स्थाने चकारः तस्य अनन्तरं छत्वम् अत्रापि तादृशमेव महत् अधिकं शस्त्रं तकारस्य स्थाने चकारः शकारस्य स्थाने छकारः चकारः अस्ति श्चुत्वं कारणेन चकारः आगच्छति अत्र छकारः छत्वे गच्छत् अधिकं छात्रः तात् समानमेव चुत्वम् अनन्तरं छत्वम् एकनिमिषम् अत्र मिस्टेक् अस्ति शकारः आगच्छति छात्रः
जस्ट् न न चित्वं एतत् न चित्वं भवति चत्वं किल चत्वमेव चित्वम् अत्र अलो चत्वं नास्ति चत्वं नास्ति शास्त्र इति भवति चेत् शास्त्र इति आगच्छति एतत् न भवति अभवत् अधिकं शिवम् अत्र अभवत् शिवं तकारस्य स्थाने चित्वम् अनन्तरं चत्वम् अनन्तरं छत्वं सम्यक् तस्य श्रीमत् अधिकं शरच्चन्द्रः चन्द्रः इति अस्ति अत्रापि तकारस्य प्रथमं स्थाने चकारः चित्वम् अनन्तरं अनन्तरं शकारः अस्तु केचन अभ्यासः वयं कुर्मः महत् अधिकं शास्त्रम् इति अस्ति अत्र पश्यतु तकारः अनन्तरं शकारः महत् शास्त्रं महत् शास्त्रं प्रथमं चित्वम् अनन्तरं चत्वं गच्छत् छात्रः अत्र छत्वसन्धिमध्ये अस्ति अहमेकवारं दृष्ट्वा वदामि तत् कथम् अत्र छत्वसन्धिमध्ये आगच्छति इति अहमपि किञ्चित् कन्फ्यूस्ड् भवामि अस्तु महत् शास्त्रं किं भवति अत्र प्रथमं चित्वम् अनन्तरं चत्वं महत् शास्त्रं वेरी गुड महत् शास्त्रम् इति आगच्छति अस्तु अनन्तरं पतत् अधिकं हिमं पतद्धिमं जस्त्वम् अनन्तरं सम्यक् अनन्तरं पूर्वसवर्णसन्धिः सम्यक् अत्र पूर्वसवर्णसन्धिः छत्वं न तद् अधिकं श्लोकः तत् श्लोकः सम्यक् तद् इति अस्ति तृतीयवर्णः प्रथमे किं प्रथमं जस्त्वं प्रथमं चत्वं चत्वम् अनन्तरं श्चुत्वं तस्य अनन्तरमेव छत्वम् अस्तु तत् श्लोकः उत् अधिकं श्वासः उच्छ्वासः अस्तु एतत् छत्वमेव धावद्धरिणः इति अस्ति विच्छेदं कथं भवति धावत् हरिणः सन्धि किं पूर्वसवर्णसन्धि हकारः आगच्छति चेत् पूर्वसवर्ण शकारः आगच्छति चेत् छत्वं सम्यक् अत्र भिषक् अधिकं शेते हकारः भिषक् सम्यक् भिषक् शेते छत्वं विकल्पेन भवति अनन्तरं सत् धेतुः सत् अधिकं हेतुः पूर्वसवर्णं हेतुः सन्धि किं पूर्वसवर्णसन्धि षड् अधिकं हाराः तदपि पूर्वसवर्णसन्धिः सम्यक् षड्हाराः सम्यक् बहु सम्यक् अस्तु क्रीडत् शिशुः क्रीडत् अधिकं शिशुः
सत्व छत्वसन्धि त्वं मोचनं ङ इति आगच्छति किल त्वग् नासिकसन्धि वा भगिनि त्वक् मोचनं सन्धि किम् अनुनासिक वा सारी अनुनासिकसन्धि अनुनासिक अनुनासिकसन्धि एव एकनिमिषम् विकल्प त्वं मोचनं त्वक् मोचनम् अनुनासिकसन्धि हसन् वदत् दमडागमसन्धि नमुडागमसन्धि हसन् अवदत् हसन् अधिकं अधिकम् अवदत् सम्यक् नमुडागमसन्धि विपन्निवेदनं विपत् अधिकं निवेदनं तदपि दमडागमसन्धि विपद् that is अनुनासिक अनुनासिकसन्धि सम्यक् अनुनासिकसन्धि षट् खाद्यानि षड् खाद्यानि षड् खाद्यानि सम्यक् this one what we have to say that is chatvam or jastvam why jastvam it will not come because the word that we are joining is here shad so what will come after joining yes so that is what should come okay so it is chartvasandhi karkasha vyanjanam is the right side so chartvasandhi correct tandamarukam tat damarukam tam damarukam sandhi kim अनुस्वार सन्धि अनुनासिकम् ओ परवर्ण सन्धि परसवर्ण सन्धि अनन्तरं शरच्चन्द्रः शरत् चन्द्रः शरत् अधिकं चन्द्रः श्चुत्वसन्धि सम्यक् विद्वान् लिखति सन्धि this is also परसवर्ण सन्धि सम्यक् नकारः अनन्तरं लकारः अतः परसवर्ण अनुनासिकसहित लकारः अस्ति सम्यक् त्वन्निवासः अनुनासिकसन्धि सम्यक् अनुनासिकसन्धि अभवत् शिवम् श्चुत्वम् and then chatvam श्चुत्वम् अनन्तरं चत्वम् okay so we finish off all the vyanjana sandhis are over you should now practice every day you should practice and remember what is the niyama whatever are the niyamas you should remember that okay that is important otherwise we will get confused okay then what will happen we will know how to do the vichedam but we will never know what is the name of the sandhi that's what
that is where we will always get confused. We will do the vichedam, it is not a big problem. Saying tvang mochanam, tvak mochanam, I know. But then after that, what is the sandhi? Sandhi. Oh, purva savarna, no, anunasika, That is no, what anuswaraha, no. We will keep on telling something or the other. So you have to practice and try remembering what sandhi is, which sandhi has what type of niyama. That you have to do. Okay, this is because I know when I was also in this stage, probably even still now I have doubts. I feel I am confused, always confused. So it takes some time for me to look into it, and then I recollect, oh no, this is what it is. So keep practicing. Okay, so we'll meet in the next class. Okay. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्रीगुरुभ्यो नमः. हरिः ॐ. हरि ओं तत्सत्. We'll meet in the next class. धन्यवादः. When shall we get this slide to discuss with college?